विद्युद्गता आसीत् विद्युद्गता वर्तते। श्रोतुं शक्यते खलु? श्रूयते महोदय। मोबैल् नेट्तः कुर्वन्नस्मि। तस्याम् आत्मानुरूपायाम् आत्मजन्मसमुत्सुकः विलम्बितफलैः कालं सनिनाय मनोरथैः सन्तानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमं स्निग्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ प्रावृषेण्यं पयोवाहं विद्युदैरावताभिव मा भूदाश्रमपीडेति परिमेयपुरःसरौ अनुभावविशेषात्तु सेनापरिवृताभिव सेव्यमानौ सुखस्पर्शैः शालनिर्यासगन्धिभिः पुष्परेणोत्किरैर्वातैराधूतवनराजिभिः मनोभिरामाः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षड्जसंवादिनीः केका द्विधा भिन्नाः शिखण्डिभिः परस्पराक्षिसादृश्यमधुरोज्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु इति। एतावत्पर्यन्तम् अस्माभिः दिलीपस्य वर्णनं ज्ञातम्। इदानीं दिलीप सुदक्षिणायाः एकेन श्लोकेन वर्णनं करोति। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीदध्वरस्येव दक्षिणा इति। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणा इति आसीत् अध्वरस्य इव दक्षिणा। तस्य इति तच्छब्दस्य पुल्लिङ्गे सर्वनाम शब्दः षष्ठे एकवचनं। दाक्षिण्यरूढेन इति तृतीय एकवचनं वर्तते। नाम्ना इति नामन् नकारान्त नपुंसकः तृतीय एकवचनं वर्तते। मगधवंशजा मगधवंशजा इति आकारान्त स्त्रीलिङ्गशब्दः प्रथम एकवचनं। पत्नी इति ईकारान्त स्त्रीलिङ्गः प्रथम एकवचनं। सुदक्षिणा इति आकारान्त स्त्रीलिङ्गः प्रथम एकवचनं। इति अव्ययम्। आसीत् असभुवि धातुः लङ्लकारे प्रथमपुरुष एकवचनं। अध्वरस्य अकारान्त पुल्लिङ्गः षष्ठे एकवचनं। इव इति अव्ययम्। दक्षिणा इति आकारान्त स्त्रीलिङ्गः प्रथम एकवचनं। दाक्षिण्यरूढेन इत्यत्र समासः वर्तते। दाक्षिण्येन रूढं दाक्षिण्यरूढम् इति तृतीय तत्पुरुषसमासः। अत्र दक्षिणशब्दस्य दक्षिणः सरलोदार परच्छन्दानुवर्तिषु इति परच्छन्दानुवर्तित्वम् इति दक्षिणशब्दस्य अर्थः। तथा दक्षिणस्य भावः दाक्षिण्यं। दाक्षिण्येन रूढं दाक्षिण्यरूढम् इति
तृतीया तत्पुरुष समासः नाम अन्यचित्तानुवर्तनेन प्रसिद्धेन इत्यर्थः। मगधवंशज मगधस्य वंशः मगधवंशः मगधवंशे जाता मगधवंशजा इति उपपदसमासः अस्ति कृदन्तशब्दः। एवं रूपेण अत्र समासद्वयमस्ति। अत्र उपमालङ्कारः अपि अस्मिन् श्लोके वर्तते। इदानीम् अन्वयः एवमस्ति तस्य मगधवंशजा दाक्षिण्यरूढेन नाम्ना सुदक्षिणा इति अध्वरस्य दक्षिणा इव पत्नी आसीत्। तस्य राज्ञः दिलीपस्य मगधवंशजा मगधकुले मगधः इति राजा अपि वर्तते मगधः इति देशः। अतः तत्कुले उत्पन्ना दाक्षिण्यरूढेन अन्यचित्तानुवर्तनेन प्रसिद्धेन इति उक्तम्। अत्र अन्यचित्तानुवर्तनम् इत्युक्ते दिलीपस्य पत्नी सुदक्षिणा। अतः दिलीपस्य मनोनुकूलतया अथवा चित्तानुसरणेन प्रसिद्धेन नाम्ना अभिधानेन अध्वरस्य यज्ञस्य दक्षिणा यज्ञस्य पत्नी भवति दक्षिणा। अतः अध्वरस्य पत्नी इव यथा तथा सुदक्षिणा इति एतन्नाम्नी इति भार्या पत्नी आसीत् अवर्तत। दिलीपस्य सुदक्षिणा इति पत्नी आसीत्। नाम्ना सुदक्षिणा कथं सुदक्षिणा इति चेत् दाक्षिण्यरूढत्वेन सा सुदक्षिणा इति अन्वर्थनामधेया इति उच्यते। नाम नाम यथा वर्तते तथैव अर्थः अपि। सुदक्षिणा इति तस्याः नामकरणं कथम् इति चेत् सा दाक्षिण्यरूढा वर्तते। नाम दिलीपस्य मनोनुकूलतया सा वर्तते इति कृत्वा तस्याः नाम अपि सार्थकं जातं सुदक्षिणा इति। सुष्ठु दक्षिणः यस्याः सा नाम सम्यक्तया दिलीपस्य अनुसरणम् अथवा तस्य मनोनुकूलतया सा व्यवहरति प्रवर्तते इति कृत्वा तस्याः नाम अपि सार्थकं जातम् इति अन्वर्थनामधेया सा सुदक्षिणा दिलीपस्य पत्नी आसीत्। नाम यज्ञस्य पत्नी दक्षिणा यथा वर्तते तथैव दिलीपस्य पत्नी सुदक्षिणा अपि आसीत् इति। अत्र यज्ञस्य पत्नी दक्षिणा दिलीपस्य पत्नी सुदक्षिणा। तत्र यज्ञो गन्धर्वः तस्य पत्नी अप्सरसः इति उच्यते। यज्ञो गन्धर्वः तस्य दक्षिणा अप्सरसः इति तत्र वेदे। अतः यज्ञः तस्य पत्नी यज्ञस्य पत्नी दक्षिणा इति प्रसिद्धं वर्तते। अतः अत्र अध्वरस्य दक्षिणा इति उपमानं दत्तम्। यज्ञस्य पत्नी दक्षिणा यथा यज्ञानुकूलतया प्रवर्तते यज्ञस्य सफलत्वेन प्रवर्तते तद्वत् दिलीपस्य पत्नी सुदक्षिणापि दिलीपस्य सफलत्वेन आसीत् इति।
द्रष्टुं शक्यते खलु एतत्? दृश्यते महोदय। हा, अतः दाक्षिण्यरूढेन नाम्ना, दाक्षिण्यरूढं नाम सुदक्षिणा इति सार्थकं नाम इति। एतादृशम् अर्थं मनसि निधाय नामकरणं कृतम् इति नार्थः, परन्तु प्रसङ्गवशात् तस्याः नाम यथा वर्तते तथैव तस्याः व्यवहारोऽपि, अतः अन्वर्थनामधेयम् इति उच्यते। तादृशी सा सुदक्षिणा इति दिलीपस्य पत्नी आसीत्। यथा यज्ञस्य पत्नी दक्षिणा यज्ञस्य चित्तानुवर्तनेन प्रवर्तते, तथैव यतोहि यज्ञस्य साफल्यं दक्षिणया एव भवति इति शास्त्रमपि कथयति। तत्रापि शास्त्रपङ्क्तयः अपि वर्तन्ते। दक्षिणायाः दाक्षिण्यं नामर्त्विजो दक्षिणत्वप्रापकं ते दक्षन्ते दक्षिणां प्रतिगृह्य इति तत्र वाक्यं वर्तते। नाम दक्षिणाप्रदानेनैव सः यज्ञः सफलो भवति इति शास्त्रं कथयति। अतः यज्ञस्य साफल्यमिति दक्षिणा, तथैव दिलीपस्य साफल्यमिति सुदक्षिणा इति तात्पर्यं कथयितु कामः कालिदासः एवं वर्णयति। महोदय, तत्र रूढेन इत्यत्र इव अर्थेन वा? रूढेन लैक् प्रसिद्धं प्रसिद्धम् प्रसिद्धमिति। अस्तु, पर धन्यवादः। परमनोनुकूलतया प्रसिद्धेन नाम्ना इति। सुदक्षिणा इति नाम प्रसिद्धं जातं। किमर्थं प्रसिद्धं जातम् इति चेत् सा दिलीपस्य चित्तानुकूलतया प्रवर्तते स्म, अतः एव तस्य नाम एव प्रसिद्धं जातम्। इयं सुदक्षिणा वस्तुतः सुदक्षिणा एव इति, न केवलं नाम्ना, व्यवहारेणापि इति। इदानीं व्यवहारे वयं कस्यचित् बालकस्य नाम रामः इति स्थापयामः। सः रामवत् व्यवहरति चेत् रामः भवति, यदि रावणवत् व्यवहरति चेत् रामः कथं भवति? परन्तु वयं रामः सा भवेदिति हेतोः रामः इति स्थापयामः। रावणः इति कस्यचित् नाम स्थाप्यते वा? न स्थाप्यते। यतोहि नाम तदर्थमेव स्थाप्यते सः उत्तमः भवेदिति। न भवति चेत् किं कर्तुं शक्नुमः? तथा न, सुदक्षिणाविषये यथा नाम तथैव। यथा रामविषयेपि, श्रीरामस्य विषयेपि रमन्ते योगिनः अत्र इति रामः, अन्वर्थ नामधेयं तत्र श्रीरामस्य। यतोहि यथा नाम तथा तस्य व्यवहारः। तद्वत् सुदक्षिणायाः विषयेपि उच्यते। सुदक्षिणा इति नाम सार्थकं जातं। किमर्थमिति चेत् सा दाक्षिण्येन रूढा, दाक्षिण्येन प्रसिद्धा जाता। दाक्षिण्येन इत्युक्ते दिलीपस्य चित्तानुसरणेन सा प्रसिद्धा, दिलीपस्य अनुकूलतया सा प्रसिद्धा इति कृत्वा, दिलीपस्य प्रियपत्नी इति कृत्वा सा सुदक्षिणा इति अर्थेन सह अपि प्रसिद्धा जाता इति तात्पर्यम्। अतः अन्वर्थनामधेयम् इति उच्यते। अग्रे दिलीपस्य पत्नी एषा सुदक्षिणा तस्य अत्यन्तं प्रिया आसीत् इति तत्र वर्णयति। कलत्रवन्तमात्मानमवरोधे महत्यपि दयामेने मनस्विन्या लक्ष्म्या च वसुधाधिपः। कलत्रवन्तम् आत्मानम् अवरोधे महति अपि तया मेने मनस्विन्या लक्ष्म्या च
वसुधाधिपः कलत्रवन्तं कलत्रवत् इति तकारान्त पुल्लिङ्गशब्दः द्वितीयैकवचनं वर्तते कलत्रवान् कलत्रवन्तौ कलत्रवन्तः कलत्रवन्तम् इति आत्मानम् आत्मन् इति नकारान्त पुल्लिङ्गः द्वितीयैकवचनम् आत्मा आत्मानो आत्मानः आत्मानमिति अवरोधे अवरोधः अकारान्त पुल्लिङ्गः सप्तमी एकवचनम् अवरोधः इत्युक्ते अन्तःपुरमित्यर्थः महति महत् इति तकारान्त पुल्लिङ्ग शब्दः सप्तमी एकवचनं महान् महान्तौ महान्तः महान्तं महान्तौ महतः महति महतोः महत्सु इति सप्तमी एकवचनम् अपि इति अव्ययं तया इति तत्शब्दः स्त्रीलिङ्गे सा तेताः इति तया इति तृतीय एकवचनं मेने इति मन ज्ञाने इत्यपि अस्ति मन मनु अवबोधने इत्यपि अस्ति उभयथापि लिट्लकारे समानं भवति मन्यते मनुते इति भिन्न भिन्न गणे धातुद्वयमस्ति अर्थसमानः मेने मेनाते मेनिरे मेनिषे मेनाथे मेनिध्वे मेने मेनिवहे मेनिमहे इति चलति लिट्लकारे प्रथमपुरुषे एकवचनं मनस्विन्या मनस्विनी इति ईकारान्त स्त्रीलिङ्ग शब्दः तृतीय एकवचनं लक्ष्मी इति ईकारान्त स्त्रीलिङ्गः तृतीय एकवचनं लक्ष्मीः लक्ष्म्यौ लक्ष्म्यः एवं चलति च इति अव्ययं वसुधाधिपः अकारान्त पुल्लिङ्गः प्रथम एकवचनं कलत्रवन्तम् इति तद्धितान्त शब्दः कलत्राणि अस्य सन्ति इति कलत्रवान् तदस्यास्तिस्मिन् इति मतु प्रत्ययः अतः तद्धितान्त शब्दः मनस्विन्या इति प्रशस्तं मनः अस्याः इति मनस्विनी अस्मायामेधास्रजो विनिः इति विनिप्रत्ययः स्त्रीलिङ्गे मनस्विनी इति भवति पुल्लिङ्गे मनस्वी तेजस्वी यशस्वी इति भवति स्त्रीलिङ्गे मनस्विनी यशस्विनी तेजस्विनी एव वसुधाधिपः वसूनि दधाति अथवा वसूनि धत्ते इति वसुधा वसुधा इति भूमि पृथ्वी वसुधायाः अधिपः वसुधाधिपः इति षष्ठी तत्पुरुष समासः राजानो बहुवल्लभाः इति उक्तिः अस्ति राज्ञां बहुपत्न्यः भवन्ति इति अतः नाम यत्र ते देशं जयन्ति राज्यं जयन्ति राष्ट्रं वा जयन्ति तत्र विवाहः भवति स्म तदा तत्र यः पराजितो भवति सः स्वपुत्र्याः दायित्वं समर्पयति स्म यः जयति तस्मै राज्ञे इति पुराकाले अतः तत्र राजानो बहुवल्लभाः इति तदा उक्तिः वर्तते तेषां विषये तद्वत् दिलीपस्यापि तथा अनेकपत्न्यः आसन् इति उच्यते बहुपत्न्यः आसन् परन्तु तथा अनेकपत्न्यः सन्ति चेदपि पत्नीत्वेन सुदक्षिणा एका एव आसीत् तर्हि बहुपत्नीत्वमिति राज्ञां विषये यदुच्यते तत् कथं संगच्छते कलत्रवान् एषः राजा इति कथं संगच्छते इति चेत् वसुधा वसुधा इति स्त्री पृथ्वी तस्याः अधिपः अतः वसुधा इति सः पत्नीत्वेन मन्यते स्म एवं राज्यलक्ष्मीः लक्ष्म्या च इति उक्तम् राज्यलक्ष्मीः अपि भवति मनस्विन्या इति मनस्विनी सुदक्षिणा इति एवं रूपेण तिस्रः पत्न्यः इति विचिन्त्य सः आत्मानं बहुपत्नीत्वं मन्यते स्म इति वस्तुतः अनेकपत्न्यः सन्ति चेदपि वस्तुतः एका एव पत्नी
सुदक्षिणा। तर्हि बहुपत्नीत्वं कलत्रवन्तं कलत्रवान् राजा इति कथं भवति? राजानुबहुवल्लभाः इति उक्तेः कथं तत्र अन्वयः इति चेत् राज्यलक्ष्मीः इति एका पत्नी, वसुधा पृथ्वी इति एका पत्नी, एवं सुदक्षिणा इति स्वपत्नी पट्टमहिषी वर्तते एव। अतः एवं रूपेण बह्व्यः पत्न्यः जाताः। अतः आत्मानं बहुपत्नीवन्तं नाम कलत्रवन्तं सः मन्यते स्म इति आशयम् अत्र वर्णयति। इदानीम् अन्वयं पश्यामः। वसुधाधिपः अवरोधे महति अपि मनस्विन्या तया च लक्ष्म्या आत्मानं कलत्रवन्तं मेने। वसुधाधिपः पृथ्वीपतिः सः दिलीपः अवरोधे महति अपि अंतःपुरवर्गे अधिके विद्यमानेपि नाम बह्व्यः पत्न्यः सन्ति चेदपि इत्यर्थः। मनस्विन्या नाम स्वमनोनुकूलतया या वर्तते तया सुदक्षिणया दृढ़चित्तया सुदक्षिणया पत्न्या च तथा च लक्ष्म्या राज्यलक्ष्म्या आत्मानं स्वं कलत्रवन्तं मेने पत्नीवन्तं मन्यते स्म। नाम अंतःपुरवर्गे अनेकाः स्त्रियः अनेकाः पत्न्यः सन्ति चेदपि सः दिलीपः सुदक्षिणया राज्यलक्ष्म्या एवं वसुधया, यतो हि वसुधाधिपः इति उक्तमेव, अतः वसुधया च सः आत्मानं बहुपत्नीत्वं मन्यते स्म। अतः वस्तुतः पत्नीत्वेन सः दिलीपः केवलं सुदक्षिणामेव मनुते स्म इति तात्पर्यम्। अतः राजानो बहुवल्लभाः इति सूक्तेः अपि सार्थक्यं वर्णयति कालिदासः। पुनः एकपत्नीत्वमपि तत्र वर्णयति। एकपत्न्यामेव तस्य उपगमनमपि अत्र वर्णयति। अतः अंतःपुरवर्गे अवरोधे पत्नी बहुत्वमस्ति चेदपि स्वकीय चित्तस्य अनुवर्तिन्या तया सुदक्षिणया एवं राज्यश्रिया च आत्मानं बहुपत्नीत्वं मन्यते स्म। तत्र वसुधाधिपः इति उक्त्वा क्षम्यतां महोदय, तत्र मेने इति उत्तमपुरुष एकवचनं यदि वयं स्वीकुर्मः चेत् कालिदासः एव एवं चिन्तयति वा? न न न, वसुधाधिपः इति अस्ति खलु, कर्तृवाक्यं किमस्ति? वसुधाधिपः। वसुधाधिपः दिलीपः मेने इत्यर्थः। कालिदासः न, वसुधाधिपः दिलीपः मेने, तथा दिलीपः चिन्तितवान् इति कालिदासः तस्य पक्षेण वर्णयति। तस्मिन् पक्षे नाम दिलीपस्य पक्षे दिलीपस्य व्यवहारं सः कालिदासः एवं वर्णयति। नाम राजा दिलीपः एव आं महोदय, मेने प्रथमपुरुष एकवचन उत्तमपुरुष एकवचन समानं कारणेन समानं भवति, परन्तु अत्र प्रथमपुरुष एकवचनमेव। अस्तु महोदय, धन्यवादः। वसुधाधिपः मन्यते स्म इति, नाम दिलीपः तथा मन्यते स्म इति कालिदासः वर्णयति। तो हि तत्र बहुपत्नीत्वमपि दर्शनीयं,
परन्तु एकपत्नीत्वमपि तत्र व्यवहारे वक्तव्यं। तत् कथं शक्येत इति विचिन्त्य कालिदासः एवं रूपेण तत्र वर्णयति। नाम उभयविरोधः अपि न स्यात् तस्मिन् काले। कदा कदा कस्मिन् युगे तस्मिन् युगे एवम् आसीत् इति सः कालिदासः अनेन माध्यमेन वर्णयितुम् इच्छति। अतः अहम् एवं मन्ये इति तत्र वक्तुं न शक्यते। अहं दिलीपः एवं मन्ये इति मन्ये स्म इति उत्तमपुरुषैकवचने वक्तुं न शक्यते। अतः सः एवं मन्यते स्म इति दिलीपस्य आशयं, दिलीपस्य व्यवहारं, दिलीपस्य चरित्रं कालिदासः एवं रूपेण वर्णयति। इदानीं बहुभ्यः वर्षेभ्यः दिलीपस्य सन्तानं नासीत्। बहुकालः अतीतः, परन्तु मनोरथः न सिद्धः। एवमेव बहु समयः यापितः इति वर्णयति। तस्यामात्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बितफलैः कालं सनिनाय मनोरथैः। तस्याम् आत्मानुरूपायाम् आत्मजन्म समुत्सुकः विलम्बितफलैः कालं सः निनाय मनोरथैः। तस्याम् इति जानन्त्येव सप्तमे एकवचनम्, आत्मानुरूपायाम् इति आकारान्तस्त्रीलिङ्गः सप्तमे एकवचनम्, आत्मजन्म समुत्सुकः आकारान्तपुल्लिङ्गः प्रथम एकवचनं, विलम्बितफलैः मनोरथैः। अतः विलम्बितफल इति आकारान्तपुल्लिङ्गः तृतीया बहुवचनं, कालम् इति आकारान्तपुल्लिङ्गः द्वितीय एकवचनं, सः इति जानन्ति प्रथम एकवचनं, निनाय इति नीञ् प्रापणे इति धातुः परस्मैपदे लिट् लकारे प्रथमपुरुषे एकवचनं, निनाय निन्यतुः निन्युः, निनयथ निन्येथ निन्यथुः निन्य, निनाय निनय निन्युव निन्युम इति लिट् लकारे। मनोरथैः आकारान्तपुल्लिङ्गः तृतीया बहुवचनम्, आत्मानुरूपायाम् आत्मनः अनुरूपा, आत्मानुरूपा तस्यामिति षष्ठी तत्पुरुषसमासः। आत्मजन्म समुत्सुकः, आत्मनः जन्म यस्य सः आत्मजन्मा, आत्मजन्मा इत्युक्ते पुत्रः इत्यर्थः। आत्मनः जन्म यस्य सः, यस्य पुत्रस्य आत्मनः उत्पत्तिः। आत्मा वै पुत्रनामासि इति वेदः। अहमेव पत्न्याम् उद्भवामि इति तस्य अर्थः। आत्मा वै पुत्रनामासि इति उच्यते। अतः अहमेव पुत्रत्वेन आगच्छामि इति तस्य आत्मजन्म इति पुत्रः। पुत्रे समुत्सुकः, आत्मजन्मनि समुत्सुकः, आत्मजन्म समुत्सुकः इति सप्तमी तत्पुरुषसमासः। विलम्बितफलैः, विलम्बितं फलं येषान्ते, विलम्बितफलाः तैः विलम्बितफलैः इति बहुव्रीहि समासः। मनोरथाः, मनोरथैः इति मनसः रथाः, मनसः रथाः मनोरथाः। रथः इति अत्र इच्छार्थे वर्तते। रथः इति सः रथः नास्ति, व्यवहारे यः प्रसिद्धः। अतः अत्रापि षष्ठी तत्पुरुषसमासः एवं रूपेण समासो वर्तते। इदानीम् अन्वयः एवमस्ति, सः आत्मानुरूपायां तस्याम् आत्मजन्म समुत्सुकः विलम्बितफलैः मनोरथैः कालं निनाय। सः राजा दिलीपः आत्मानुरूपायां स्वसदृश्यां स्व अनुरूपायां तस्यां पत्न्यां सुदक्षिणायां
आत्मजन्म समुत्सुकः पुत्रोत्पत्तौ उत्कण्ठितः अथवा पुत्रोत्पत्तिं कामयमानः अथवा पुत्रं कामयमानः पुत्रम् इच्छन् सः दिलीपः विलम्बितफलैः विलम्बेन बहुकालं यावत् फलदातृभिः मनोरथैः नाम इच्छाविशेषैः अथवा आशाभिः कालं निनाय समयं यापितवान्। नाम विलम्बितफलैः इति उच्यते, असफलैः इति न उच्यते। अतः कालिदासस्य एकैकः शब्दः अपि अस्माभिः ज्ञातव्यः। विलम्बितफलैः पुत्रोत्पत्तौ विलम्बः तु अस्ति, अतः मनोरथः एतावता न सिद्धः, परन्तु मनोरथः न सिद्ध्यति इति न। अतः अनेन वयं ज्ञातुं शक्नुमः कालान्तरे अवश्यं तस्य सन्तानं भवति इति इदानीमेव अनेन श्लोकेन वयं ज्ञातुं शक्नुमः। अग्रे नाम पुत्रोत्पत्तिः तस्य वर्तते इति, नो चेत् असफलैः इति वक्तुं शक्यते। असफलैः मनोरथैः इति तथा न वदति। विलम्बितफलैः, फलं तु समये न प्राप्तम्, अतः तस्य यः मनोरथः कः इत्युक्ते सुदक्षिणायां पुत्रोत्पत्तिः, आत्मानुरूपायां पत्न्यां पुत्रोत्पत्तिः इति मनोरथः। परन्तु सः मनोरथः विलम्बितफलः, नाम अग्रे बहु विलम्बेन फलं दास्यति। एवं रूपेण सः दिलीपः पत्न्यां पुत्रत्वम् इच्छति स्म, परन्तु एवमेव विवाहो भूत्वा बहुसमयः यापितः, बहुसमयः जातः, परन्तु एतावता पुत्रोत्पत्तिः न जाता इति अस्मिन् श्लोके वर्णयति। बहुकालं यावत् सन्तानं नासीदिति अनेन श्लोकेन कालिदासः वर्णितवान्। अग्रे इदानीं सः दिलीपः बहुकालं यावत् प्रतीक्षां कृत्वा विलम्बितफलः सः दिलीपः सन्तानप्राप्त्यर्थं किमपि अनुष्ठानं कर्तुम् इच्छन् राज्यभारं मन्त्रिषु समर्पयति इति समर्पितवान् इति वर्णयति। अतः अनेन श्लोकेन सः मन्त्रिषु राज्यभारं समर्पितवान्। सन्तानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे। सन्तानार्थाय विधये स्वभुजात् अवतारिता तेन धूः जगतः गुर्वी सचिवेषु निचिक्षिपे। सन्तानार्थाय, सन्तानार्थ इति अकारान्त पुल्लिङ्गः, चतुर्थे एकवचनमस्ति। विधये, विधि इति इकारान्त पुल्लिङ्गः, चतुर्थे एकवचनं। स्वभुजात्, स्वभुज इति अकारान्त पुल्लिङ्गः, पञ्चमे एकवचनं। अवतारिता इति आकारान्त स्त्रीलिङ्गः, प्रथम एकवचनं। तेन इति जानन्ति, तृतीय एकवचनं। धूः, धुर् इति रकारान्त स्त्रीलिङ्गः। धूः धुरौ धुरः, धुरं धुरौ धुरः एवं रूपेण चलति। धूः इति रकारान्त स्त्रीलिङ्गः, प्रथम एकवचनं। जगतः इति तकारान्त नपुंसकः। जगत् जगति जगन्ति, जगतः जगतोः जगताम् इति षष्ठे एकवचनं। गुर्वी इति ईकारान्त स्त्रीलिङ्गः। गुरुशब्दस्य स्त्रीलिङ्गे गुर्वी इति भवति। गुर्वी इत्युक्ते गुरुशब्दस्यापि अनेके अर्थाः सन्ति। अत्र भारः इत्यर्थः। गुरुः, भारः, ह्रस्वः, गुरुः एवं रूपेणापि तत्र वर्तते। गुर्वी इति ईकारान्त स्त्रीलिङ्गः, प्रथम एकवचनं। सचिवेषु अकारान्त पुल्लिङ्गः, सप्तमी बहुवचनं। निचिक्षिपे, क्षिप प्रेरणे इति धातुः। लिट्लकारे नि उपसर्गः, प्रथम एकवचनं। कर्मणि,
तेन निक्षिपे क्षिप्यते इत्यस्य निक्षिपे निचिक्षिपे इति भवति लिट् लकारे क्षिपति चिक्षेप क्षिप्यते चिक्षिपे तेन इति कर्मणि अस्ति तेन दिलीपेन गुर्वी निचिक्षिपे धूः निचिक्षिपे निक्षिप्ता इत्यर्थः धूः निक्षिप्ता अतः कर्मणि लिटि प्रथमपुरुषैकवचनमस्ति चिक्षिपे चिक्षिपाते चिक्षिपिरे चिक्षिपिषे चिक्षिपाथे चिक्षिपिड्वे चिक्षिपे चिक्षिपिवहे चिक्षिपिमहे इति भवति अन्वयः एवमस्ति तेन संतानार्थाय विधये स्वभुजात् अवतारिता जगतः गुर्वी धूः सचिवेषु निचिक्षिपे तेन दिलीपेन संतानार्थाय संतानमेव प्रयोजनं यस्य विधेः तादृश विधये अनुष्ठानाय स्वभुजात् निजबाहोः इति पंचमी बाहुतः इत्यर्थः अवतारिता अवरोपिता जगतः गुर्वी संसारस्य गुर्वी इत्युक्ते दुर्भरः भर्तुम् अशक्यः धूः भारः सचिवेषु मंत्रिषु निचिक्षिपे आरोपिता स्थापिता इत्यर्थः संतानार्थाय संतानमेव अर्थः यस्य सः संतान प्राप्तिः एव प्रयोजनं यस्य यस्य इत्युक्ते यस्य अनुष्ठानस्य यस्य विधेः संतान प्राप्तिरेव प्रयोजनं तदर्थमेव सः अनुष्ठानं कर्तुम् इच्छति इति स्वस्य भुजः स्वभुजः तस्मात् इति षष्ठी तत्पुरुष समासः संतानार्थाय इत्यत्र बहुव्रीहि समासः अतः संतानार्थाय विधे संतान प्राप्तिरेव प्रयोजनं यस्य अनुष्ठानस्य तादृश अनुष्ठानाय सः दिलीपः किं कृतवान् स्वभुजात् न स्वभुजे यः भारः राज्यभारः राज्यनिर्वहणभारः प्रजापरिपालनभारः आसीत् तं भारं सः अवतारितवान् अवतार्य स्वयमेव गन्तुं न शक्नोति अतः मन्त्रिषु तादृश दुर्भरं भारम् अतएव गुर्वीधूः इति वदति यतोहि दिलीपः पराक्रमी वर्तते तस्य विषये तु एतावता वर्णनं कृतं तादृशः दिलीपः यदि राज्यभारम् अवतारयति तर्हि तं भारं कस्मै ददाति इति सन्देहो भवति अतः स्वसामर्थ्यानुसारं ये मंत्रिणः वर्तन्ते तेषु सचिवेषु न केवलम् एकस्मिन् मंत्रिणि एकस्मिन् सचिवे सचिवेषु बहुषु सचिवेषु सः स्वकीयं राज्यभारं निक्षिप्तवान् येन प्रजापरिपालनम् अथवा राज्यनिर्वहणं राज्यपरिपालनं प्रजापरिपालनं सम्यक्तया भवेत् अन्यथा स्वयं राज्यभारम् अवतार्य यदि गच्छति तर्हि पुनः राज्ये अन्यथा भवति व्यवहारः तेन कारणेन सचिवेषु स्वकीयभारं निक्षिप्य सः संतानार्थम् अनुष्ठानं कर्तुं प्रतिष्ठते इति तात्पर्यम् अग्रे सः अनुष्ठानार्थं स्वकीयभारं मंत्रिषु संस्थाप्य अग्रे अनुष्ठानं कर्तुम् इच्छति इति अतः राजा दिलीपः पुत्रप्राप्त्यर्थम् अनुष्ठानं कर्तुम् इच्छन् स्वकीयं राज्यभारं मंत्रिषु स्थापितवान् मंत्रिषु आरोपितवान् इति तात्पर्यम् अवगतं वा तावत्पर्यन्तम् अतः एतावता भिन्नभिन्नविषयाः आगताः आदौ तावत् पत्न्याः सुदक्षिणायाः वर्णनं
सा तस्याः परिचयः उक्तः। अनन्तरं पत्न्यां सुदक्षिणायां सः पुत्रम् इष्टवान्। बहुभ्यः वर्षेभ्यः पुत्रोत्पत्तिः न जाता। पुत्रं प्राप्तुम् अथवा पुत्रं प्राप्तुम् इच्छन् सः अनुष्ठानं कर्तुम् इष्टवान्। तन्निमित्तं स्वकीयः राज्यभारः मन्त्रिषु स्थापितः, येन एकाग्रतया पत्न्या सह सः पुत्रकामेष्टियागं वा अथवा सन्तानार्थं यः विधिर्वर्तते, यदनुष्ठानं वर्तते, तत् कर्तुं सः समर्थो भवेत्। यतोहि दीर्घसत्राणि भवन्ति, तत्र सत्रमपि पुनः राज्यभारः, एतद्द्वयमपि एकस्मिन्नेव समये कष्टं भवेत्। अतः सः एकाग्रचित्तेन अनुष्ठानं कर्तुं, विधिं कर्तुं स्वभुजात् भारम् अवतार्य मन्त्रिषु निक्षिप्तवान् इति आशयं वर्णितवान्। इतः परं सः अनुष्ठानं कर्तुं तु इष्टवान्। तर्हि कुलपुरोहितस्य आवश्यकता भवति। कुलपुरोहितः कः इत्युक्ते वसिष्ठः। इक्ष्वाकुवंशस्य कुलपुरोहितो वर्तते वसिष्ठः। अतः वसिष्ठस्य मार्गदर्शनं प्राप्तुं, नाम सन्तानप्राप्त्यर्थम् अनुष्ठानं कर्तव्यं। तर्हि किम् अनुष्ठानं कर्तव्यं? पुत्रप्राप्तिः कुतः विलम्बिता इति एतादृशसन्देहाः ये वर्तन्ते, तान् प्रष्टुम्, अनुष्ठानं कर्तुं, मार्गदर्शनं प्राप्तुं सः वसिष्ठस्य आश्रमं प्रति पत्न्या सह प्रस्थितवान् इति अग्रे क्रमेण वर्णयति। अतः तथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् इति अग्रे अनुवर्तते। तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् इति अग्रिमश्लोकेषु अनुवर्तते। अथ अभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोः जग्मतुः आश्रमम् इति। अथ इति अव्ययम्, अभ्यर्च्य इति ल्यबन्तमव्ययम्, विधातारम् इति स्रष्टा प्रजापतिर्वेधा विधाता विश्वसृड्विधिः इति विधाता इति ब्रह्म इत्यर्थः। विधातृशब्दः ऋकारान्तपुल्लिङ्गः, द्वितीयैकवचनं विधाता विधातारौ विधातारः विधातारम् इति। प्रयतौ इति प्रयत इति आकारान्तपुल्लिङ्गः प्रथमा विभक्तौ द्विवचनमस्ति। पुत्रकाम्यया, पुत्रकाम्या इति आकारान्तस्त्रीलिङ्गः, तृतीयैकवचनमस्ति। पुत्रं काम्यति, पुत्रम् आत्मनः इच्छति इति पुत्रकाम्या तया। पुत्रकाम्यया नाम पुत्रम् आत्मनः प्राप्तुम् इच्छा इत्यर्थः। तौ इति जानन्ति दम्पती, दम्पति इति इकारान्त पुल्लिङ्गशब्दः, द्वितीय प्रथमा द्विवचनमस्ति। जाया च पतिश्च दम्पती इति नित्यद्विवचनान्तशब्दः। दम्पती, जाया च पतिश्च दम्पती। तत्र जाया शब्दस्य स्थाने दम् इति निपात्यते। जायायाः दम् एवं जम्, दम्पति जम्पति जायापति इति वर्तते अमरः। दम्पति इत्युक्ते जायापति इत्यर्थः। जाया शब्दस्य स्थाने दम् इति भावः, दम् इति आदेशः निपात्यते। राजदन्तादिषु परमिति तत्र जाया शब्दस्य दम् भावः निपातितः। अतः नित्यद्विवचनान्तशब्दः। वसिष्ठस्य इति आकारान्तपुल्लिङ्गः, षष्ठ्यैकवचनमस्ति। गुरोः इति उकारान्तपुल्लिङ्गः, षष्ठ्यैकवचनं। जग्मतुः इति गमलृगतौ इति धातुः गच्छति इत्यस्य लिटि प्रथमपुरुषद्विवचनं। जगाम जग्मतुः, जग्मुः।
जगमिथ जगन्थ जग्मथुः जग्म जगाम जगम जग्मिव जग्मिम इति भवति। आश्रमम् आश्रम इति अकारान्त पुल्लिङ्गः इति एकवचनम्। एवं रूपेण शब्दपरिचयः समासश्च। इदानीम् अन्वयः एवमस्ति। अथ विधातारम् अभ्यर्च्य पुत्रकाम्यया प्रयतौ तौ दंपती पुत्रकाम्यया पूर्वमपि वक्तुं शक्यते। तत्र अर्थानुसारं भिन्नभिन्नरूपेण वयम् अन्वयं वक्तुं शक्नुमः। अथ पुत्रकाम्यया इत्यपि आदौ वक्तुं शक्यते। अथ पुत्रकाम्यया प्रयतौ तौ विधातारम् अभ्यर्च्य गुरोः वसिष्ठस्य आश्रमं जग्मतुः। अथवा अथ विधातारम् अभ्यर्च्य पुत्रकाम्यया प्रयतौ तौ दंपती एवमपि वक्तुं शक्यते। अतः अर्थानुसारम् अत्र अन्वयः वक्तुं शक्यते, कोऽपि क्लेशः नास्ति। अथ अनन्तरं पुत्रकाम्यया इति यदि स्वीकुर्मः, पुत्रेच्छया पुत्रप्राप्तीच्छया प्रयतौ पवित्रौ तौ सुदक्षिणादिलीपौ दंपती जायापति तौ सुदक्षिणादिलीपौ इत्यर्थः। विधातारम् अभ्यर्च्य ब्रह्माणं पूजयित्वा स खलु पुत्रादिभिरुपास्यते इति मान्त्रिकाः पठन्ति। स इत्युक्ते ब्रह्मा पुत्रार्थिभिः उपास्यते इति वाक्यमस्ति। नाम सन्तानं ये इच्छन्ति ते ब्रह्माणं पूजयन्ति इति तस्य अर्थः। अतः तादृशौ सुदक्षिणादिलीपौ ब्रह्माणम् अभ्यर्च्य कुलगुरोः वसिष्ठस्य वसिष्ठनामकस्य महर्षेः आश्रमं वासस्थानं जग्मतुः गतवन्तौ। अतः इदानीं राज्यभारं मन्त्रिषु निक्षिप्य तौ दंपती पवित्रौ शुद्धौ पुत्रकाम्यया पुत्रप्राप्तीच्छया ब्रह्माणम् अभ्यर्च्य गुरोः वसिष्ठस्य आश्रमं प्रति प्रस्थितवन्तौ इति अत्र तात्पर्यं वर्णयति। अतः प्रसिद्धं वाक्यम् अस्ति, प्रसिद्धं वाक्यं वर्तते, ये पुत्रार्थिनः ते ब्रह्माणं पूजयेयुः। अतः प्रसिद्धेन वाक्येन सः ब्रह्माणं पत्न्या सह अभ्यर्चितवान्, पूजितवान्। तथा संपूज्य गुरोः वसिष्ठस्य आश्रमं प्रति प्रस्थितवान् इति वर्णयति। तत्र गमनावसरे मार्गे नाम दिलीपस्य प्रासादात् गुरोः वसिष्ठस्य आश्रमं प्रति गमनसमये ये ये अनुभवाः मार्गे प्राप्ताः तान् अनुभवान् अत्र कालिदासः दिलीपपरतया वर्णयति अग्रे। नाम तौ दंपती सुदक्षिणा दिलीपौ रथमारुह्य सेनाभिः सह वसिष्ठस्य आश्रमं प्रति प्रस्थितवन्तौ, परन्तु मार्गेऽपि केचन अनुभवाः भवन्ति। मार्गे प्राप्यं प्रदेशं प्राप्तिपर्यन्तं तत्र मार्गे केचन अनुभवाः भवन्ति। तान् अनुभवानपि दिलीपस्य अनुभवानपि दिलीपे तत्र दृष्टान् विषयानपि अत्र कालिदासः प्रकल्प्य वर्णयति अग्रे। अतः एतावत्पर्यन्तं सः दिलीपः
स्वकीयं राज्यभारं मन्त्रिषु निक्षिप्य स्वयं पत्न्या सह ब्रह्माणम् अभ्यर्च्य कुलगुरोः वसिष्ठस्य आश्रमं प्रति पत्न्या सह प्रस्थितवान् इति अस्मिन् श्लोके वर्णितवान्। अग्रे रथमारुह्य सः प्रस्थितवान् इति वसिष्ठस्य आश्रमं प्रस्थितवान्। नाम एकेन रथेन तौ द्वावपि एकेन रथेन गतवन्तौ। नाम एकस्मिन् रथे उपविश्य वसिष्ठस्य आश्रमं प्रति प्रस्थितवन्तौ गतवन्तौ इति वर्णयति। स्निग्धगम्भीरनिर्घोषमेकं स्यन्दनमास्थितौ प्रावृषेण्यं पयोवाहं विद्युदैरावताविव। स्निग्धगम्भीरगो निर्घोषम् एकं स्यन्दनम् आस्थितौ प्रावृषेण्यं पयोवाहं विद्युदैरावतौ इव इति अत्रापि उपमालङ्कारः विद्यते। स्निग्धगम्भीरनिर्घोषम् इति अकारान्तपुल्लिङ्गः द्वितीयैकवचनम्, एकम् इति अकारान्तपुल्लिङ्गः द्वितीयैकवचनं, स्यन्दनम् इति अकारान्तपुल्लिङ्गः द्वितीयैकवचनं, आस्थितौ इति अकारान्तपुल्लिङ्गः प्रथमा द्विवचनं, प्रावृषेण्यम् इति अकारान्तपुल्लिङ्गः द्वितीयैकवचनं, पयोवाहम् इत्यपि अकारान्तपुल्लिङ्गः द्वितीयैकवचनं, विद्युदैरावतौ इव विद्युदैरावत इति अकारान्तपुल्लिङ्गः प्रथमा द्विवचनम्, इव इति अवयवम्। स्निग्धगम्भीरनिर्घोषम् स्निग्धश्चासौ गम्भीरश्च स्निग्धगम्भीरः इति कर्मधारय समासः। स्निग्धः इत्युक्ते मधुरः, गम्भीरः इत्युक्ते गभीरः, मधुरगम्भीरः, मधुरः अपि वर्तते परन्तु गम्भीरः अपि अस्ति। अतः स्निग्धगम्भीरः निर्घोषः इत्युक्ते ध्वनिः, निर्ह्रादः शब्दः। स्निग्धगम्भीरः निर्घोषः यस्य सः स्निग्धगम्भीरनिर्घोषः। कः इत्युक्ते रथः, स्यन्दनः। रथः कीदृशः इति वर्णयति। रथः स्निग्धगम्भीरनिर्घोषः। रथस्य ध्वनिः मधुरः वर्तते, नाम कर्कशः नास्ति। रथस्य गमनं यदि शृणुमः, शब्दं शृणुमः, तर्हि मधुरः अपि भवति परन्तु गम्भीरः अपि भवति। तादृश स्निग्धगम्भीर शब्दवान् वर्तते रथः। तादृशं रथम् आरुह्य तौ गतवन्तौ इति आशयः। प्रावृषेण्यं, प्रावृषि एण्यः, प्रावृषि भवः, अत्र एण्यप्रत्ययः, प्रावृषि एण्यः इति एण्यप्रत्ययः भवति। तद्धितशब्दः अयं, तद्धितान्तशब्दः। प्रावृषि इत्युक्ते वृष्टिकाले भवः प्रावृषेण्यः, प्रावृषि एण्यः इति सूत्रम्। प्रावृषि भवः प्रावृषेण्यः तद्धितान्तशब्दः। नाम वृष्टिकाले भवः, वृष्टिकाले विद्यमानः। पयः वहति इति पयोवाहः उपपदसमासः। पयः पयांसि, जलम् इत्यलानि इत्यर्थः, जलानि वहति। पयोवाहः इत्युक्ते मेघः। अभ्रं मेघो वारिवाहस्तनयत्नुर्बलाहकः, तत्र पयोवाहः इति मेघः इत्यर्थः। उपपदसमासः कृदन्तशब्दः। विद्युदैरावतौ, विद्युत् च ऐरावतश्च विद्युदैरावतौ इति द्वन्द्वसमासः। ऐरावतः इत्युक्ते अभ्रमातङ्गः, आकाशगजः इत्यर्थः। ऐरावतः इति तत्र अष्टदिग्गजाः इति भवन्तः जानन्ति। तत्र एकः दिग्गजः भवति इन्द्रगजः। नाम पूर्वस्यां दिशि
इंद्रदिक् इंद्रस्य गजः इत्यर्थः नाम दिग्गजः ऐरावतो भ्रमातङ्गैरावणा भ्रमवल्लभाः इति अमरः अतः अभ्रमातङ्गः आकाशगजः इत्यर्थः अतः ऐरावत शब्दस्य अत्र प्रयोगः कालिदासेन कृतः विद्युत् तु आकाशे भवति तटित् सौदामिनी विद्युत् चञ्चला चपला अपि इति अमरः विद्युत् इति करंट बिजली इति आकाशे वृष्टिकाले या विद्युत् भवति तडित् भवति सा उच्यते नाम प्रकाशमाना चञ्चला इति तस्य तात्पर्यम् ऐरावतः इति आकाशगङ्गः आकाशगजः व्यापकः महान् वर्तते इति तस्य तात्पर्यम् एवञ्च शब्द परिचयः समासश्च जातः इदानीम् अन्वयः एवमस्ति स्निग्ध गंभीर निर्घोषम् एकं स्यन्दनं प्रावृषेण्यं पयोवाहं विद्युदैरावतौ इव आस्थितौ तौ दंपती गुरोः वसिष्ठस्य आश्रमं जग्मतुः इति अग्रे एवमेव अन्वयः स्निग्ध गंभीर घोषं मधुर गभीर निर्ह्रादम् एकम् अद्वितीयं नाम एकस्मिन्नेव रथे इत्यर्थः अद्वितीयं स्यन्दनं रथं प्रावृषेण्यं पयोवाहं वर्षाकाले वृष्टिकाले भवं पयोवाहं मेघं विद्युदैरावतौ तडित् पुनः अभ्रमातङ्गः च इव यथा तथा आस्थितौ आरूढौ तौ सुदक्षिणा दिलीपौ दंपती गुरोः वसिष्ठस्य आश्रमं वासस्थानं प्रति जग्मतुः गतवन्तौ नाम तौ दंपती सुदक्षिणा दिलीपौ एकमेव रथम् आरुह्य वसिष्ठस्य आश्रमं प्रति प्रस्थितवन्तौ प्रस्थान समये तौ कथं भासेते स्म इति चेत् विद्युदैरावतौ इव इति वदति नाम वृष्टिकाले मेघम् आस्थितौ आरूढौ विद्युदैरावतौ यथा भासेते तथा प्रकाशमानतया भयंकरतया अथवा व्यापकतया एतौ द्वौ भासेते स्म तत्र विद्युत् तडित् विद्युत् प्रकाशमाना इति सुदक्षिणायाः उपमानत्वेन कालिदासेन प्रयुक्तः तडित् नाम विद्युत् शब्दः एवमेव ऐरावतः इति अभ्रमातङ्गः दिग्गजः महान् भवति तस्य प्रभावः महान् भवति अतः दिलीपस्य उपमानत्वेन सः शब्दः स्वीकृतः एवं रूपेण विद्युत् इति स्त्रीलिङ्गे भवति ऐरावतः इति पुल्लिङ्गे भवति विद्युत् इति चञ्चला भवति स्त्रियाः स्वभावः अपि चञ्चलः एवं रूपेण बहुविध साम्यमादाय तत्र विद्युदैरावतौ इव इति उपमानं दर्शयति उपमानं वर्णयति कालिदासः अतः पयोवाहं पुनः वृष्टिकाले भवं पयोवाहं तदा एव वस्तुतः विद्युतः प्रसक्तिर्भवति वृष्टिकाले एव सर्वेषु समयेषु विद्युत् न भवति तडित् न भवति आकाश विद्युत् वृष्टिकाले एव भवति अतः वृष्टिकाले भवं वृष्टिकाले विद्यमानं मेघम् आरूढवन्तौ विद्युदैरावतौ इव इति अत एव सान्दर्भिकम् उपमानं ददाति नो चेत् प्रश्नः भवेत् अन्यस्मिन् समये यदि विद्युत् भवति अथवा मेघः भवति तादृशं मेघम् आरूढवान् चेत् कथं भासेत दिलीपो वा सुदक्षिणा वा इति प्रश्नः भवेत् अतः स्पष्टतया वर्णयति वृष्टिकाले विद्यमानं मेघम् आरूढवन्तौ विद्युदैरावतौ यथा भासेते तथैव स्निग्धगंभीर निर्घोषम् अद्वितीयं रथम्
आरूढवन्तौ सुदक्षिणा दिलीपौ अपि तथैव भासेते इति। अतः द्वयोरपि अत्र मधुरत्वमपि गम्भीरत्वमपि, अतः रथस्यापि तथैव वर्णनं कृतवान्। स्निग्धगम्भीरनिर्घोषम् वृष्टिकालेपि विद्युत् भवति, अनन्तरं गर्जनमपि भवति। अतः तत्र प्रकाशमानत्वं गम्भीरत्वं च एवं रूपेण बहुविध साम्यमादाय बहुविध तुलनामादाय कालिदासः एतादृश उपमानम् अत्र ददाति। अतः वृष्टिकाले मेघम् आरूढौ विद्युदैरावतौ यथा एकं मेघमारुह्य गच्छतः तथैव मधुरं गम्भीरं च अद्वितीयं रथम् आरुह्य एतौ सुदक्षिणादिलीपौ अपि गुरोः वसिष्ठस्य आश्रमं प्रति गतवन्तौ इति वर्णयति। पुनः आधुनिककाले वदामश्चेत् पति नाम दम्पत्योः सौमनस्यमपि अत्र सूचयति। नाम एकमेव रथम् एकमेव यानमारुह्य द्वौ अपि गच्छतः इति चेत् कार्यसाफल्यमपि तत्र सूचयति इति वर्णयति। अन्यथा अहम् अनेन यानेन गच्छामि, भवान् अन्येन यानेन गच्छतु इति यथा कदाचित् आधुनिकव्यवहारे भवति, तद्वत् नास्ति। नाम द्वौ अपि मिलित्वा गच्छतः इति कृत्वा तत्र कार्यसाफल्यमपि सूचयति इति तत्र व्याख्याने लिखितमस्ति। अस्तु, इदानीम् अग्रे भवति सुदक्षिणादिलीपौ एकं रथमारुह्य इदानीं प्रस्थितवन्तौ इति वर्णितवान्। तर्हि द्वावेव गतवन्तौ वा अथवा अन्येपि आसन् वा इति चेत् तौ सेना बलम् अथवा सेना बाहुल्यं विहाय आश्रमं गतवन्तौ। सेना इत्युक्ते परिमितसेना आसीत्, नाम अल्पाः एव जनाः आसन् इति। अल्पैः जनैः पुरस्सरैः अथवा सैन्यबलेन सह मिलित्वा तौ गतवन्तौ। किमर्थम् इति चेत् वर्णयति। माभूदाश्रमपीडेति परिमेय पुरस्सरौ अनुभाव विशेषात्तु सेना परिवृताविव। कथं पश्यन्तु, इदानीं यथा VIP कल्चर् इति वदामः खलु, तथा नासीत्। नाम राजा आगच्छति इत्युक्ते सपरिवारः इत्युक्ते तत्र सेनाबलं, पुनः सेनाबलम् इत्युक्ते सर्वम् आगतं, मन्त्रिणः, गजाः, रथाः, अश्वाः, पदातयः, एवं रूपेण सर्वं भवति। परन्तु दिलीपः तथा न कृतवान्। किमर्थमिति चेत् माभूदाश्रमपीडेति। एवं राजा सपरिवारं गच्छति चेत्, सपरिवारः इत्युक्ते पत्न्या सह इत्येव न, सेनया सह, महत्या सेनया सह यदि सः आश्रमं प्रति गच्छेत् तर्हि किं भवति? कदाचित् दिलीपः अनुष्ठानं कुर्वन् भवेत्, आश्रमे सर्वदा यज्ञकार्याणि चलन्ति, तर्हि राजा दिलीपः एवं सेनाबलेन सह गच्छति चेत् दूरादेव शब्दः श्रूयते। दूरादेव तत्र रथशब्दः, गजशब्दः, पुनः अश्वानां धावनशब्दः दूरादेव श्रूयते। तेन अरे केपि अत्र आगच्छन्तः सन्ति इति पुनः आश्रमे भयवातावरणमपि स्यात्, कदाचित् कुतूहलवातावरणमपि स्यात्। अतः आश्रमपीडा न स्यात्, आश्रमकार्यभङ्गः, आश्रमे ये क्रियाकलापाः भवन्ति तेषां भङ्गः न स्यात् इति धिया दिलीपः किं कृतवान् इत्युक्ते अल्पेन परिवारेण, इत्युक्ते अल्पैः पुरस्सरैः, अल्पैः अनुचरैः सह गतवान् इति। पुनः
सेनाबलमपि तस्य नावश्यकं। पूर्वमेव उक्तं खलु, तस्य सेना किं तत्र केवलं छत्रचामरवत् प्रदर्शनमात्रम् इत्येव पूर्वम् उक्तं खलु। परिच्छदः इति पूर्वमेव उक्तं, केवलं शोभामात्रमेव सेना, यतोहि तस्य प्रभावः एव तथा आसीत्। अतः पुनः सेनाबलस्य अपेक्षापि दिलीपस्य नास्ति। पुनः सः युद्धार्थं गच्छन् अस्ति वा? नास्ति। गुरोः वसिष्ठस्य आश्रमं प्रति गच्छन् अस्ति। अतः सेनायाः बलं कुतः? अतः सः अल्पैः पुरस्सरैः, अल्पैः अनुचरैः, राजा इत्युक्ते तस्य सेवार्थं केचन अनुचराः परिचारकाः आवश्यकाः भवन्ति। अतः केवलं तानेव अत्यावश्यकजनानेव स्वीकृत्य सः गतवान् इति अत्र वर्णयति। मा भूत् आश्रमपीडा इति परिमेयपुरस्सरौ अनुभावविशेषात् तु सेनापरिवृतौ इव इति अत्र उत्प्रेक्षालङ्कारः वर्तते। आश्रमपीडा मा इति अव्ययं, भूत् भूत् इति अभूत् इत्यर्थः। अभूत् अभूताम् अभूवन् अभूः अभूतम् अभूत अभूवम् अभूव अभूम इति भूधातोः लुङ् लकारे प्रथमपुरुषैकवचने वर्तते। अत्र मा इति अस्ति, माङ् इति अव्ययम्, अतः नमाङ्योगे, माङि लुङ् नमाङ्योगे इति सूत्रद्वयमस्ति। माङ् इति अव्ययस्य प्रयोगे लुङ् लकारस्य प्रयोगः करणीयः, अतः अभूत् इति लुङ् लकारस्य प्रयोगः। एवमेव माङ् इति शब्दस्य प्रयोगे धातोः अडाटौ अपि न भवतः। नमाङ्योगे इति अस्ति, माङ्योगे अडाटौ नस्तः, धातोः अडागमोऽपि न भवति। अतः अभूत् इत्यत्र अ इति यः वर्तते अडागमः, अट् इति आगमः, सः अपि न भवति। अतः मा भूत् इत्येव भवति, मा अभूत् इति नापेक्षितं। मा भूत् इति, मा भूत्, मा भैषीः इत्यादि प्रयोगाः सन्ति। अतः मा भूत् तथा मा भूत् इति वयं वदामः व्यवहारे, तत्र अभूत् इत्यर्थः। अकारस्य प्रयोगो न भवति, अडागमस्य प्रयोगः निषिध्यते। अतः अभूत् इति लुङ् लकारः। आश्रमपीडा, आश्रमस्य पीडा, आश्रमपीडा इति षष्ठी तत्पुरुषसमासः, आकारान्त स्त्रीलिङ्गशब्दः, प्रथमैकवचनम् इति अव्ययं। परिमेयपुरस्सरौ, परिमेयपुरस्सर इति अकारान्त पुल्लिङ्गशब्दः, प्रथमा द्विवचनमस्ति। परिमेयाः पुरस्सराः ययोः तौ, ययोः सुदक्षिणादिलीपयोः परिमेयः पुरस्सरः, तो परिमेयाः पुरस्सराः इति बहुव्रीहिसमासः। अनुभावविशेषात्, अनुभावस्य विशेषः, अनुभावविशेषः षष्ठी तत्पुरुषसमासः, अकारान्त पुल्लिङ्गः, चतुर्थी पंचमी एकवचनं, तु इति अव्ययं। सेनापरिवृतौ, सेनया परिवृतौ, सेनापरिवृतौ, तृतीया तत्पुरुषसमासः, अकारान्त पुल्लिङ्गः, प्रथमा द्विवचनमस्ति, इव इति अव्ययम्। एवं रूपेण समासः शब्दपरिचयश्च। अन्वयः एवमस्ति, आश्रमपीडा मा भूत् इति परिमेयपुरस्सरौ अनुभावविशेषात् तु सेनापरिवृतौ इव स्थितौ तौ सुदक्षिणादिलीपौ वसिष्ठस्य गुरोः आश्रमं जग्मतुः। एवं रूपेण तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् इति पूर्वं या पङ्क्तिः उक्ता सा पङ्क्तिरेव सर्वत्र अनुवर्तते। सः दिलीपः पत्न्या सह कैश्चित् अनुचरैः सह गतवान्। किमर्थम् इति चेत् आश्रमपीडा मा भूत्, वसिष्ठस्य आश्रमस्य बाधः न स्यात् इति कृत्वा परिमेयपुरस्सरौ, परिमेय इत्युक्ते परिमितः नाम अल्पाः, अल्पैः अनुचरैः युक्तौ, अल्पैः परिचारकैः युक्तौ तौ सुदक्षिणादिलीपौ अनुभावविशेषात् तेजसः अतिशयकारणेन, पराक्रमस्य अतिशयकारणेन अल्पैः अनुचरैः युक्तावेव तौ गतवन्तौ। यतोहि पूर्वमेव दिलीपस्य पराक्रमः प्रभावः उक्तः। अतः तादृशैः
अल्पैः अनुचरैः युक्तौ तौ सुदक्षिणादिलीपौ वसिष्ठस्य आश्रमं प्रति प्रस्थितवन्तौ। अल्पैः अनुचरैः सह युक्तौ तावपि सेनापरिवृतौ इव सैन्येन युक्तौ इव दृश्यते स्म। यतोहि अत एव उच्यते अनुभावविशेषात्। अल्पैः अनुचरैः युक्तः अपि दिलीपः सेनाबलेन सह वर्तत इव भासते स्म, तौ भासेते स्म। तस्य दिलीपस्य प्रभावः एव तथा आसीत्। अतः अल्पैः अनुचरैः युक्तः चेदपि सः सेनया सह एव आवृतः, सेनया सह एव सैन्यबलेन युक्तः इव सः भासते स्म इति अत्र उत्प्रेक्षा वर्तते, न तु उपमा। सेनापरिवृतौ इव तथा दृश्यते, तस्य प्रभावः तथा आसीत् इति अत्र वर्णितवान्। अतः आश्रमस्य पीडा यथा न स्यात् तथा अल्पैः अनुचरैः युक्तः अथवा युक्तौ तौ सुदक्षिणादिलीपौ वसिष्ठस्य आश्रमं प्रति प्रस्थितवन्तौ इति। अल्पैः युक्तौ चेदपि सेनया परिवृतौ, सेनया आवृतौ इव, नाम परितः पुरतः अभितः पृष्ठतः पार्श्वतः सर्वत्र सेनाबलम् अस्तीव भासते स्म, तथा तयोः प्रभावः आसीत्। यतोहि तथा तस्य तेजः कारणेन, तेजसः अतिशयकारणेन तौ अल्पैः युक्तौ चेदपि सेनापरिवृतौ इव भासेते स्म इति तस्य आशयः। अवगतं वा? अवगतं। कोऽपि सन्देहः नास्ति। अतः आश्रमपीडा न भवेत् इति हेतोः अल्पानेव अनुचरान् स्वीकृत्य तौ गतवन्तौ। यतोहि सेना बलं स्वीकृत्य गन्तव्यस्य अपेक्षा नास्ति, यतोहि स्वयं दिलीपस्य प्रभावः एव तथा वर्तते, अथवा तयोः प्रभावः एव तथा वर्तते। यदि राजा गच्छन् वर्तते तर्हि सपरिवारं सेनाबलेन सह यदि गच्छेदिति शास्त्रमस्ति चेदपि तत्र आश्रमपीडा न स्यात्, पुनः तस्य प्रभावः एव तथा अस्ति। अतः कारणद्वयम्। एकं तु आश्रमपीडा न भवेत्, बहुसेनाबलं नयति चेत् पुनः तत्र आश्रमः लघु भवति, तर्हि 1 किलोमीटर् अथवा बहु दूरं यावत् सेनाबलं स्थापनीयं भवेत्। तत्रैव विश्रान्तिः, तेषां पुनः भोजनव्यवस्था, आवासव्यवस्था, एवं रूपेण आहत्य आश्रमजनानाम् अथवा आश्रमस्य पीडा एव भवति, आश्रमक्रियाकलापेषु भङ्गः एव भवति। अतः अल्पमेव बलं स्वीकृत्य गतवान् अथवा अल्पैः अनुचरैः सह गतवान् इति। अपरं तु तस्य प्रभावः एव अस्ति, तस्य तेजः एव वर्तते। अतः सेनाबलस्य अपेक्षा एव नास्ति इति पूर्वमेव उक्तं दिलीपस्य वर्णनसन्दर्भे। अतः एतत् कारणद्वयं भवति अल्पैः जनैः सह गमने। अनन्तरम् इदानीं सुदक्षिणादिलीपौ प्रस्थितवन्तौ रथमारुह्य। तर्हि गमनसमये प्रवासे मार्गे सुखदवायोः सेवनं कृतवन्तौ। नाम शीतलवायुः, उत्तमः वायुः प्रवहति स्म इति वर्णयति। सेव्यमानौ सुखस्पर्शैः शालनिर्यासगन्धिभिः पुष्परेणोत्किरैर्वातैराधूतवनराजिभिः। सेव्यमानौ सुखस्पर्शैः शालनिर्यासगन्धिभिः पुष्परेणोत्किरैः वातैः आधूतवनराजिभिः। सेव्यमानौ इति अकारान्त पुल्लिङ्गः प्रथमाद्विवचनं। सुखस्पर्शैः इति एतत् सर्वमपि वातैः इत्यस्य विशेषणं। सुखस्पर्शैः शालनिर्यासगन्धि इत्यादि विशेषणानि वातैः इत्युक्ते वायुभिः इत्यर्थः। वाताः वायवः
अतः तस्य विशेषणं सुखस्पर्शैः, सुखः स्पर्शः, सुखमस्य अस्ति इति सुखः, सुखः स्पर्शः येषान्ते सुखस्पर्शाः, येषां वायूनां स्पर्शः सुखकरः, नाम पीडादायकः वायुः नासीत् इति तात्पर्यं। सुखस्पर्शः नाम गमनसमये अत्यन्तं नाम योग्यः वायुः वहति चेत् अस्माकं प्रवासेपि सौख्यं भवति। अन्यथा घर्मवायुः वहति चेत् अथवा वायुः एव न वहति चेत् प्रवासे पीडा भवति। अतः प्रवासे वायोः आनुकूल्यं वर्णयति प्रथमम्। अतः सुखस्पर्शैः, सुखं सुखः स्पर्शः येषां ते सुखस्पर्शाः तैः इति बहुव्रीहि समासः। शालनिर्यासगन्धिभिः, शालतरुः इति पूर्वं सर्जतरुः इति पूर्वमेव उक्तं। शालवत् विशालः इति दिलीपस्य वर्णनावसरे पूर्वम् उक्तं। तदा शालः इत्युक्ते महान् वृक्षः, सर्जतरुः वृक्षः। शालनिर्यासगन्धिभिः, शालनिर्यासगन्धिन् इति नकारान्तपुल्लिङ्गशब्दः तत्र, अथवा बहुव्रीहि अपि वक्तुं शक्यते। शालनिर्यासगन्धिभिः इति इकारान्तपुल्लिङ्गः अपि वक्तुं शक्यते उभयथापि बहुव्रीहि समासे। शालेभ्यः निर्यासाः, शालनिर्यासाः, शालनिर्यासाः, शालनिर्यासानां गन्धः अस्ति येषाम् इति शालनिर्यासगन्धिनः तैः शालनिर्यासगन्धिभिः इति तद्धितान्तशब्दः। शालनिर्यासानां गन्धः अस्य येषाम् अस्ति इति शालनिर्यासगन्धिनः इति अतैनिठनौ इति इनि प्रत्यये शालनिर्यासगन्धिन् इति नकारान्तः भवति। शालनिर्यासाः इत्युक्ते शालवृक्षाणां निर्यासाः, निर्यासाः नाम रसः, ततः शालवृक्षेभ्यः निर्गताः ये रसाः, तेषां रसानां गन्धः, नाम तेषां रसानां गन्धः सुष्ठुगन्धः भवति। नाम वायोः सह गन्धः मिलति चेत् तत्र परिमलं नाम सुवासना भवति, आघ्रातुं योग्यः भवति सः गन्धः अथवा सः वायुः। अतः तादृशगन्धेन सह वायुः युक्तः, वायवः युक्ताः इति तस्य आशयः। अत्र तद्धितवृत्तिर्वर्तते। पुष्परेणूत्किरैः, पुष्पाणां रेणवः, पुष्परेणवः, उत्किराः पुष्पाणां रेणवः, पुष्परेणवः, पुष्परेणूनाम् उत्किराः, पुष्परेणूत्किराः इति षष्ठीतत्पुरुषसमासः। उत्किराः, उत्कीर्णाः, पुष्पाणां रेणवः, धूलयः याः भवन्ति ताः धूलयः उत्कीर्णाः। पुष्पाणां यतोहि वायुप्रवाहेण, वायुवहनेन पुष्पाणां याः धूलयः भवन्ति ताः स्प्रेड् नाम उत्कीर्णाः भवन्ति, तादृशैः वातैः इत्यर्थः। एवं आधूतवनराजिभिः, पुष्परेणोत्किर, सुखस्पर्श, शालनिर्यासगन्धि सर्वेपि पुल्लिङ्गे वर्तन्ते, यतोहि वातैः इत्यस्य विशेषणानि। वात इति अकारान्तपुल्लिङ्गः तृतीया बहुवचनम्। आधूतवनराजिभिः, वनानां राजयः, राजयः इत्युक्ते पङ्क्तयः इत्यर्थः। आधूताः वनराजयः यैः ते, आधूतवनराजयः वायवः। आधूताः इत्युक्ते किञ्चित् कम्पिताः, वनानां पङ्क्तयः यैः वायुभिः, नाम महान् वायुः अपि नासीत्। महान् वायुः भवति चेत् पुनः वृक्षाः एवं पुनः नम्राः भवन्ति, येन पुनः वृष्टेः भयं वा अथवा वृक्षाणां पतनभयं वा भवितुमर्हति। अतः वनानां पङ्क्तयः ईषत् कम्पिताः, नाम
लघुवायुः इत्यर्थः। तथा महान् वायुरपि नास्ति, वायुः अभावः अपि नास्ति इति वायोः अपि आनुकूल्यं प्रवासे वर्णयति। दिली सुदक्षिणादिलीपयोः प्रवासे वायोः आनुकूल्यं नाम वायुः अपि सुदक्षिणादिलीपयोः सेवां कृतवान् इति आशयम् अत्र वर्णयति। अतः तैः वायुभिः सेव्यमानौ इति तात्पर्यम्। अन्वयं पश्यामः। सुखस्पर्शैः शालनिर्यासगन्धिभिः पुष्परेणूत्किरैः आधूतवनराजिभिः वातैः सेव्यमानौ तौ सुदक्षिणादिलीपौ गुरोः वसिष्ठस्य आश्रमं जग्मतुः इति अन्वयः। सुखस्पर्शैः प्रियं स्पर्शं कुर्वद्भिः शालनिर्यासगन्धिभिः सर्जतरुवृक्षाणां निस्यन्दनानां गन्धयुक्तैः पुष्परेणूत्किरैः कुसुमानां परागैः विक्षिप्तैः आधूतवनराजिभिः वने विद्यमानानां वृक्षाणां किञ्चित् कंपनं कुर्वद्भिः वातैः वायुभिः पवनैः सेव्यमानौ परिचर्यमाणौ तौ दंपती सुदक्षिणादिलीपौ वसिष्ठस्य आश्रमं प्रति गतवन्तौ इति। नाम वायुना सेव्यमानौ तौ गतवन्तौ। वायुः कीदृशः आसीत् इत्युक्ते सुखस्पर्शः। अस्माकं नाम सुदक्षिणादिलीपयोः प्रवासे वायुः अनुकूलः आसीत्। कथम् अनुकूलः इत्युक्ते सुखं स्पर्शं कुर्वन् आसीत्। नाम कठोरः वायुः भवति अथवा घर्मः वायुः भवति चेत् सुखस्पर्शः न भवति। अत्यन्तं शीतलवायुः भवति चेदपि सुखस्पर्शः न भवति, शैत्यं भवति। अतः अनुकूलवायुः आसीत्, सुखस्पर्शवान् वायुः आसीत्। पुनः शालनिर्यासगन्धिभिः शालनिर्यासगन्धेन युक्तः आसीत्। नाम शालवृक्षस्य निर्यासाः इत्युक्ते निस्यन्दनाः ये भवन्ति, खुश्बू इति वदामः, स्मेल् नाम परिमलं। स्मेल् इत्युक्ते दुर्गन्धः नास्ति, सुगन्धः। तादृश सुगन्धेन निर्यासानां सुगन्धः, तैः सुगन्धैः युक्तः आसीत् वायुः। तेन आघ्राणेऽपि वायोः आनुकूल्यं वर्णितवान्। पुनश्च पुष्परेणोत्किरैः वायुः कथं कियता वेगेन वहति स्म इत्युक्ते पुष्पाणां परागाः केवलम् उत्प्लवन्ते स्म अथवा उत्किरन्ति स्म, तावानेव वायुः। वृक्षोत्पाटनसमर्थः वायुः न, पुष्पपरागोत्पाटनसमर्थः वायुः तावदेव। अतः वायोः तादृशम् आनुकूल्यम् अत्र वर्णितवान्। पुनश्च प्रवाससमये वृक्षाः अपि किञ्चित् कंपन्ते स्म, तादृशः अल्पः वायुः आसीत्। अतः वने वृक्षाणां पङ्क्तयः याः भवन्ति, ताः पङ्क्तयः किञ्चित् कम्पिताः। नाम वृक्षसमूहः किञ्चित् कंपते स्म, तादृशः एव वायुः। नाम न अधिकः वायुः न अल्पः वायुः, अत्यन्तम् अनुकूलः वायुः वहति स्म इति वर्णितवान्। वायोः आनुकूल्यं प्रवासे वर्णितवान् तात्पर्यम्। अग्रे कः अनुभवः पुनः प्राप्तः इति चेत् मयूराः, पिकाक्स्, मयूराः तत्र शब्दं कुर्वन्ति स्म। केकावाणी मयूरस्य केकाः कुर्वन्ति स्म, के के इति। मयूराणां वाणीः अपि शृण्वन्तौ तौ गतवन्तौ इति वर्णयति। मनोभिरामा शृण्वन्तौ रथने विस्वनोन्मुखैः षड्जसंवादिनीः केकाद्विधा भिन्नाः शिखण्डिभिः। षड्जं मयूरो वदति इति वर्तते। षड्जं निशादर्शभगान्धार षड्जमध्यमधैवताः पंचमश्चेत्यमी सप्ततन्त्री कंठोत्थिता स्वराः
इति स्वराः सप्त सन्ति स रे ग म प ध नि स इति वदामः वयं तत्र निषादर्श निषाद इत्युक्ते नि स्वरः एवं रूपेण तत्र षड्जस्वरः वर्तते षड्भिः जातः इति षड्जः षड्जस्वरः मयूरेण कथ्यते अतः मयूरः षड्जं वदति इति अतः षड्जस्वरं तत्र योजितवान् षड्जसंवादिनीः केकाः इति तत्र मयूरवाणीं मयूरकेकाः शृण्वन्तौ तौ गतवन्तौ इति मनोभिरामाः मनसः कृते अनुकूलाः केकाः मनोभिरामाः अकारान्त पुल्लिङ्गः न अत्र केकाः इति अस्ति अतः मनोभिरामाः इति आकारान्त स्त्रीलिङ्गः द्वितीया बहुवचनं मनोभिरामाः शृण्वन्तौ इति शृण्वत् तकारान्त पुल्लिङ्गः प्रथमा द्विवचनं रथनैमिस्वनोन्मुखैः अकारान्त पुल्लिङ्गः तृतीया बहुवचनं षड्जसंवादिनीः षड्जसंवादिनी इति ईकारान्त स्त्रीलिङ्गः द्वितीया बहुवचनं केकाः इति आकारान्त स्त्रीलिङ्गः द्वितीया बहुवचनं द्विधा इति आकारान्त स्त्रीलिङ्गः प्रथम एकवचनं भिन्नाः द्विधा इति अव्ययमस्ति भिन्नाः इति आकारान्त स्त्रीलिङ्गः द्वितीया बहुवचनं शिखण्डिभिः इति शिखण्डिन् नकारान्त पुल्लिङ्गः तृतीया बहुवचनमस्ति मनोभिरामाः मनसः अभिरामाः मनोभिरामाः इति षष्ठी तत्पुरुषसमासः रथनेमि स्वनोन्मुखैः रथस्य नेमी रथनेमी रथनेम्योः स्वनः रथनेमि स्वनः रथनेमि स्वनेन उन्मुखाः रथनेमि स्वनोन्मुखाः इति तृतीया तत्पुरुषसमासः रथस्य नेमि इत्युक्ते रथस्य चक्रस्य अन्ते चक्रप्रान्तभागः नाम टयर् इति वयं पूर्वं ज्ञातवन्तः तत्र पूर्वं आमनोर्वर्त्मनः परम् इति तस्मिन् श्लोके नेमि शब्दः आगतः अतः रथनेमि स्वनोन्मुखैः रथस्य टयर् यद्वर्तते तस्य शब्देन उन्मुखाः नाम मुखम् उपरि कृतवन्तः मयूराः इत्यर्थः अत्र तृतीया तत्पुरुषसमासः षड्जसंवादिनीः षड्जेन संवादिन्यः षड्जसंवादिन्यः इत्यपि तृतीया तत्पुरुषसमासः शिखण्डम् अस्ति येषामिति शिखण्डिनः इति तद्धितान्तशब्दः एवं रूपेण वृत्तिः अन्वयः एवमस्ति रथनेमि स्वनोन्मुखैः शिखण्डिभिः द्विधा भिन्नाः षड्जसंवादिनीः मनोभिरामाः केकाः शृण्वन्तौ तौ जग्मतु रथनेमि स्वनोन्मुखैः इत्युक्ते रथस्य चक्रप्रान्तयोः शब्दं श्रुत्वा मुखम् उपरि कुर्वाणैः नाम रथस्य अन्तिमभागः टयर् यद्भवति तस्य शब्दं श्रुत्वा तयोः रथचक्रयोः शब्दं श्रुत्वा मुखम् उपरि कृतवन्तः मयूराः तादृशैः शिखण्डिभिः मयूरैः द्विधा भिन्नाः द्विप्रकाराः भेदम् आपन्नाः के इति एवं रूपेण द्विधा भिन्नाः षड्जसंवादिनीः षड्जेन सदृशीः नाम सकार स्वरः यः वर्तते तेन समानाः मनोभिरामाः मनसः कृते अनुकूलाः केकाः मयूरवाणीः शृण्वन्तौ आकर्णयन्तौ तौ सुदक्षिणादिलीपौ वसिष्ठस्य आश्रमं प्रति गतवन्तौ नाम प्रवाससमये मयूराणां वाणीः शृण्वन्तौ तौ गतवन्तौ इति एवं रूपेण दिलीपस्य रथः मार्गे
गच्छन् वर्तते, मयूराः अरण्ये भवन्ति, तादृशमयूराः रथस्य शब्दं श्रुत्वा मुखम् उपरि कृतवन्तः। मुखम् उपरि कृत्वा किं कृतवन्तः इति चेत् के के इति द्विधा भिन्नाः इति उच्यते। द्विधा भिन्नाः षड्ज समान स्वरयुक्ताः केकाः नाम मयूरवाणीः कृतवन्तः मयूराः। तादृश केकाः मयूरवाणीः शृण्वन्तौ तौ गतवन्तौ। केकाः कथम् इत्युक्ते मनोनुकूलाः, मनसः कृते अत्यन्तम् आह्लादकराः आह्लादकर्यः भवन्ति वाणयः भवन्ति। अतः तादृशवाणीः शृण्वन्तौ तौ गतवन्तौ इत्याशयः। अतः प्रवासे मयूराः रथस्य शब्दं श्रुत्वा मुखम् उपरि कृतवन्तः, उपरि कृत्वा पुनः कूजनं कृतवन्तः, नाम केकाः कृतवन्तः। तादृशकेकाः शृण्वन्तौ तौ अग्रे गतवन्तौ इति तात्पर्यम्। एवमेव प्रवाससमये नाम एतत् सर्वम् इदानीं प्रवाससमये किं किं दृष्टं किं किम् अनुभूतम् इति वर्णयन् वर्तते। तौ दम्पती वसिष्ठस्य जग्मुदराश्रमम् इत्यारभ्य इदानीं प्रवासानुभवः, प्रवासे किं किम् अनुभूतं किं किं दृष्टम् इति कालिदासः वर्णयति। किं दृष्टम् इदानीम् इत्युक्ते मृगद्वन्द्वं, डीर् इति वदामः, मृगद्वन्द्वं दृष्टम्। परस्पराक्षिसादृश्यमदूरोज्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु इति। एतमेकं श्लोकं पठामः। परस्पराक्षिसादृश्यम् अदूरोज्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु। परस्पराक्षिसादृश्यम् इति अकारान्त नपुंसकः द्वितीय एकवचनं। अदूरोज्झितवर्त्मसु, अदूरोज्झितवर्त्मन् इति नकारान्त नपुंसकः सप्तमी बहुवचनं। मृगद्वन्द्वेषु, मृगद्वन्द्व इति अकारान्त नपुंसकः सप्तमी बहुवचनं। पश्यन्तौ इति पश्यत् तकारान्त पुल्लिङ्गः प्रथमा द्विवचनं। पश्यन्तौ पश्यन्तः। स्यन्दनाबद्धदृष्टिषु इति इकारान्त नपुंसकः सप्तमी बहुवचनं। मृगद्वन्द्वेषु इत्यस्य विशेषणद्वयमस्ति, अदूरोज्झितवर्त्मसु स्यन्दनाबद्धदृष्टिषु इति। परस्पराक्षिसादृश्यम् इत्यत्र समासः। सदृशस्य भावः सादृश्यम्, अक्षणोः सादृश्यम् अथवा अक्षणां सादृश्यम्, अक्षिसादृश्यं, परस्परम् अक्षिसादृश्यं, परस्पराक्षिसादृश्यम् अथवा परस्परस्य अक्षिसादृश्यं, परस्पराक्षिसादृश्यम् इति षष्ठी तत्पुरुषसमासः। अदूरोज्झितवर्त्मसु, अदूरम् उज्झितं वर्त्म यैः तानि, यैः मृगद्वन्द्वैः अदूरम् उज्झितं वर्त्म, उज्झितं नाम त्यक्तम् इत्यर्थः। अदूरम् उज्झितं वर्त्म यैः तानि अदूरोज्झितवर्त्मानि तेषु इत्यर्थः। बहुव्रीहि समासः। मृगाणाम् इत्युक्ते मृग्यश्च मृगाश्च, मृगाः इति एकशेषः अस्ति। अतः मृगाणां द्वन्द्वानि, मृगद्वन्द्वानि तेषु इति षष्ठी तत्पुरुषसमासः। स्यन्दनाबद्धदृष्टिषु, स्यन्दनः इति रथः इति पूर्वम् उक्तमेव। स्यन्दने आबद्धा दृष्टिः यैः तानि, स्यन्दने आबद्धा दृष्टिः यैः तानि, यैः मृगद्वन्द्वैः स्यन्दने दृष्टिः आबद्धा, नाम रथं प्रति दृष्टिः आकृष्टा, आबद्धा इत्यर्थः। तादृश मृगद्वन्द्वेषु परस्पराक्षिसादृश्यं, मृगद्वन्द्वं नाम मृग्यः वर्तन्ते, मृगाः सन्ति,
नाम मृगल तत्र मृगयुगलं दंपती इव यथा सुदक्षिणादिलीपौ तथैव एका मृगी एकः मृगः एवं मृगद्वन्द्वं पुनः एका मृगी एकः मृगः एवं मृगद्वन्द्वम् एवं मृगद्वन्द्वानि आसन् तत्र अरण्ये गमनसमये मार्गे तादृश मृगद्वन्द्वेषु परस्पराक्षिसादृश्यं नाम मृगीषु सुदक्षिणा आत्मनः अक्षिसादृश्यं दृष्टवती मृगेषु दिलीपः आत्मनः अक्षिसादृश्यं दृष्टवान् नाम परस्पर अक्षि साम्यं दृष्टवन्तौ इति तत्र तात्पर्यं वर्णयति अन्योन्य नाम मृगेषु स्वकीय नेतृत्वं दिलीपः मृगीषु स्वकीय नेतृत्वं सा सुदक्षिणा परस्परं तत्र दृष्टवन्तौ इति वर्णयति यतोहि मृगद्वन्द्वमस्ति तत्र अत्रापि द्वन्द्वं नाम सुदक्षिणा दिलीपौ अतः तयोः नेत्रसादृश्यं वर्णयति अदूरोज्झितवर्त्मसु स्यन्दनाबद्धदृष्टिषु मृगद्वन्द्वेषु परस्पराक्षिसादृश्यं पश्यन्तौ तौ दंपती वसिष्ठस्य आश्रमं जग्मतुः इति अदूरोज्झितवर्त्मसु मार्गस्य समीपे विद्यमानेषु नाम अदूर इत्युक्ते वस्तुतः मृगाः किं कुर्वन्ति यदि अन्ये केपि आगच्छन्ति चेत् एवं प्लवनं जंप कृत्वा धावन्ति परन्तु विश्वासकारणेन दिलीपस्य उपरि अथवा सुदक्षिणा दिलीपयोः उपरि विश्वासकारणेन ते मृगाः न धावितवन्तः मार्गस्य समीपे मार्गे आसन् मार्गं परित्यज्य किञ्चिदेव दूरे नाम समीपे एव मार्गस्य समीपे एव विश्वासकारणेन धावनम् अकृत्वा स्यन्दनाबद्धदृष्टिषु रथं प्रति पश्यत्सु नाम रथमेव पश्यन्तः ते मृगाः मृगद्वन्द्वेषु इति उच्यते नाम तादृश मृगद्वन्द्वेषु मृगयुगलेषु हरिणयुगलेषु परस्पराक्षिसादृश्यम् अन्योन्यं नेत्रयोः समानतां पश्यन्तौ अवलोकयन्तौ तौ दंपती सुदक्षिणा दिलीपौ वसिष्ठस्य आश्रमं प्रति गतवन्तौ इति नाम गमनसमये तत्र मृगाः मृगाः इत्युक्ते मृगद्वन्द्वम् इति स्वीकुर्वन्तु मृगद्वन्द्वानि इति स्वीकुर्वन्तु ते मृगाः मार्गे वासन् परन्तु रथः आगतः तर्हि मार्गः त्यक्तव्यः त्यक्त्वा वस्तुतः धावन्ति ते परन्तु न धावितवन्तः विश्वासकारणेन नाम यतोहि मृगाः भीत्या धावन्ति यतोहि मृगाणाम् आखेटः भवति मृगया भवति हननं भवति तेन कारणेन भयेन वस्तुतः ते पलायन्ते धावन्ति परन्तु अत्र न धावितवन्तः मृगाः किमर्थमिति चेत् न मारयति एषः सुदक्षिणा दिलीपौ अस्मान् न मारयन्ति इति विश्वासः अतः तादृश विश्वासम् उत्पादयितुं कालिदासः किं पदं प्रयुङ्क्ते इति अदूरोज्झितवर्त्मसु अदूर इति शब्दं प्रयुङ्क्ते नो चेत् दूरं पलायन्ते इति प्रयोक्तुं शक्नोति स्म अतः विश्वासकारणेन इति तत्र लिखितम् अदूर इत्यस्य तात्पर्यं तत् न तु शब्दार्थः सुलभतया अवगन्तुं तथा शब्दः प्रयुक्तः नाम मार्गं परित्यक्तवन्तः मृगाः परित्यक्तवन्तः इत्युक्ते किञ्चिदेव दूरं स्थितवन्तः किञ्चिदेव दूरे ते मृगाः स्थितवन्तः किमर्थमित्युक्ते सुदक्षिणा दिलीपयोः उपरि तेषां विश्वासः इति अहननमपि नाम मारणार्थं ते नागताः इति भावमपि तत्र कालिदासः वर्णयितुम् इच्छति अतः अदूरोज्झितवर्त्मसु इति पदं तत्र ज्ञात्वा प्रयुङ्क्ते स्यन्दनाबद्धदृष्टिषु अतः ते किञ्चिदेव दूरे स्थित्वा मृगाः निरन्तरम् आबद्धदृष्टिषु इति उच्यते नाम निरन्तरं रथमेव पश्यन्ति स्म नाम एकया दृष्ट्या एवमेव
ते मृगाः रथमेव पश्यन्ति स्म। तादृश मृगद्वन्द्वेषु इत्युक्ते मृगयुगलेषु सुदक्षिणादिलीपौ किं दृष्टवन्तौ इति चेत् परस्पराक्षिसादृश्यं नाम मृगीषु स्वकीयनेत्रसादृश्यं सुदक्षिणा दृष्टवती, मृगेषु दिलीपः स्वकीयनेत्रसादृश्यं दृष्टवान् इति एवं परस्परं नेत्रयोः सादृश्यं नेत्रयोः समानता तौ दृष्टवन्तौ। यतोहि तत्र मृगद्वन्द्वमस्ति, अत्रापि द्वन्द्वमस्ति। द्वन्द्वं नाम दंपति, तत्रापि दंपति अत्रापि दंपति, तर्हि तयोः मध्ये परस्परं नेत्रसाम्यं तौ दृष्टवन्तौ इति आशयम् अत्र वर्णितवान्। एवं च प्रवासे मृगद्वन्द्वेषु परस्परम् अक्षिसादृश्यं तौ दृष्टवन्तौ इति तत्र मृगाः अपि दृष्टाः, मयूराः अपि दृष्टाः, एवं अनुकूलः वायुः अपि आसीत् इति एवं रूपेण अत्र प्रवासे वर्णनं। प्रवासे तयोः अनुभवं कालिदासः वर्णितवान् वर्तते। अवगतं वा? अवगतं महोदय। सर्वैः अवगतं? तावत् सुलभमासीत् वा अथवा कठिनमासीत् वा? भवान् सम्यक् पाठितवान् अतः न ज्ञायते सम्यक् वा असम्यक् वा? सम्यक् महोदय। तत् एतत् सर्वं प्रेषितमस्ति, अतः पुनः न दर्शयामि। एवञ्च अद्य अस्माभिः सुदक्षिणायाः परिचयम् आरभ्य सन्तानप्राप्त्यर्थं ब्रह्माणम् अभ्यर्च्य ब्रह्माणं पूजयित्वा सुदक्षिणादिलीपयोः गुरोः वसिष्ठस्य आश्रमं प्रति प्रस्थानं, प्रस्थाने मार्गे के अनुभवाः प्राप्ताः वस्तुतः एकेन श्लोकेनापि सः वर्णयितुं शक्नोति। नाम अत्र इतः प्रस्थितवन्तौ आश्रमं प्राप्तवन्तौ, नाम विमानेन वा केनचित् साक्षात् प्राप्तवन्तौ इति वक्तुं शक्नोति स्म खलु। परन्तु मार्गे इदानीं वयं विमानेपि पश्यामः, अधः पश्यामः, तत्र भिन्नभिन्न अनुभवाः प्राप्यन्ते। तद्वत् यानेन गमनसमयेपि वयं मार्गे पश्यामः, इदानीं बस् यानेन वा अथवा अन्ययानेन वा मार्गे भिन्नभिन्न आपणाः, भिन्नभिन्ननगराणि, भिन्नभिन्नवृक्षाः यदि ग्रामे अथवा अरण्येषु चेत् भिन्नभिन्न अनुभवाः मार्गे प्राप्यन्ते। अतः तादृशम् अनुभवमपि सः कालिदासः वर्णयितुम् इच्छति। नाम स्वयं कालिदासः तत्र दिलीपो भूत्वा नाम गमनसमये तत्र मार्गे एते विषयाः तत्र दृष्टाः इति वर्णयितुम् इच्छति। अनेन कारणेन तत्र मार्गे सौकर्यम् अथवा मार्गे किं किम् अनुभूतम्, अनुकूलवातावरणं तत्र वर्णितवान्। नाम एतत् सर्वं पश्यन्तु, यतोहि लक्ष्यं किमस्ति, सन्तानप्राप्त्यर्थम् अनुष्ठानम् अथवा सन्तानप्राप्त्यर्थं तत्र गुरोः मार्गदर्शनप्राप्तिः इति अथवा वसिष्ठस्य आश्रमस्य गमनम् इति लक्ष्यमस्ति। यद् लक्ष्यमस्ति आश्रमगमनेन वसिष्ठस्य मार्गदर्शनेन अनुष्ठानकरणेन पुत्रोत्पत्तिः इति मुख्यं लक्ष्यं यदस्ति, तत्प्राप्त्यर्थम् अनुकूलं वातावरणम् इतः एव निर्माति। नाम न केवलम् अत्र वर्णनम्, अपि तु सर्वविधं यथा वयं वदामः खलु पासिटिव् तत्र एनर्जी अथवा पासिटिव् थिंकिंग अथवा सर्वं सकारात्मकं तत्र वर्णे अनुकूलवातावरणं कल्पयति। कुतः आरभ्य? रथादारभ्य, रथे उपवेशनादारभ्य गमनपर्यन्तमपि तत्र अनुकूलवातावरणमेव वर्णयति। नाम कदापि प्रतिकूलं न जातम् इति आदितः। यतोहि एकमेव रथम् आरुह्य तौ गतवन्तौ इत्यनेन तयोः सौमनस्यं वर्णयति, तयोः अत्यन्तं सामीप्यं वर्णयति। पुनः अग्रे अनुकूलवायुः आसीत्, तर्हि तेनापि पॉजिटिव एनर्जी भवति। तर्हि यत् कार्यार्थं वयं गच्छामः तत् कार्यम् अवश्यं सेत्स्यति इति भावमपि तत्र कल्पयन्
कालिदासः अनुकूलं वातावरणं निर्माति नाम सन्तानप्राप्त्यर्थम् इति यद् लक्ष्यमस्ति सन्तानप्राप्तिः इति यद् लक्ष्यमस्ति तद् लक्ष्यम् अवश्यं सेत्स्यति इति इदानीमेव यथा अवगच्छामः अथ यथा अवगन्तव्यं तथा अनुकूलं वातावरणं तत्र कालिदासः निर्माति। अतः एतदपि अस्माभिः एषः अपि भावः अवगन्तव्यः न केवलम् एकः श्लोकः तस्य अर्थः अथवा अन्वयः एवं रूपेण परन्तु भावः कः कालिदासः एवं रूपेण किमर्थं वर्णयितुम् इच्छति इति एतादृशभावः अपि अस्माभिः कश्चन अवगन्तव्यः। तेन तस्य रसास्वादः भवति। काव्यस्य रसास्वादः कदा भवति यदा मनसः कृते आह्लादकं भवति यदा अनुकूलं वातावरणं सः श्लोकः निर्माति तदा एव रसास्वादः भवति। अन्यथा एवमेव श्लोकं पठामः अर्थः ज्ञातः अत्र अस्तु जातम् इति न परन्तु तस्य आशयः कः किमर्थम् एतत् पदं सः यतोहि कालिदासः महान् वैयाकरणः अपि अस्ति न केवलं सः कविः महान् वैयाकरणः अपि अस्ति। तस्य वैयाकरणत्वं तत्र व्याख्याकारः मल्लिनाथः सम्यक्तया टीकायां वर्णयति। नाम एतादृश तत्र कारकवैशिष्ट्यं समासवैशिष्ट्यं सन्धिवैशिष्ट्यम् इत्यादिकं सः मध्ये मध्ये तत्र प्रतिपादयति। अतः शब्दचमत्कारः अपि तत्र वर्तते। यथा अदूरोज्झितवर्त्मसु इति विचिन्त्य तादृशमेव शब्दं प्रयुङ्क्ते। यथा वसुधाधिपः इति उक्तं पश्यन्तु वसुधा इति तत्र पत्नीत्वेन स्वीकृतं राज्यलक्ष्म्या इति नो चेत् कदाचित् प्रश्नः भवति बहुपत्नीत्वमिति राजानुबहुलभः इति अस्ति अत्र राज्यलक्ष्मीः इति वर्तते सुदक्षिणा इति अस्ति तर्हि द्वेव पत्नी तर्हि बहुपत्नीत्वं कथं भवति बहुत्वं कथं भवति इति प्रश्नः भवितुमर्हति। अतः तत्र सः वसुधाधिपः इति पदेन वसुधा पृथ्वी इत्यपि एका पत्नी इति स्वीक्रियतां तर्हि तत्र बहुपत्नीत्वम् एवं रूपेण तत्र तत्र शब्दचमत्कारः अपि कालिदासेन कृतो वर्तते। एतत् सर्वम् अवगम्यते तर्हि काव्यस्य आस्वादनं रसास्वादनम् अस्माभिः कर्तुं शक्यते इति अलं विस्तरेण। धन्यवादः। महान् समयो जातः। सप्ताहे वयं मिलामः। धन्यवादः। प्रवासे स्मः इदानीं। कुत्र स्मः? प्रवासे। प्रवासः न समाप्तः। आश्रमं प्रति न गतवन्तः। यावत्पर्यन्तं तौ न प्राप्नुतः तौ न गच्छतः तावत्पर्यन्तं वयमपि प्रवासे भवामः। इतोपि कति श्लोकाः सन्ति महोदय? श्लोकास्तु सन्ति आहत्य 95 खलु इदानीं प्रथमसर्गे। प्रथमसर्गे इतोपि 50 सन्ति। यदि शुक्रवासरे समयः अस्ति चेत् महोदय शीघ्रं समापयति। तथा कुर्मः तथा चिन्तयन्नस्मि अहमपि। शुक्रवासरे कक्षा नास्ति खलु? नास्ति महोदय। तथा वयं कुर्मः अग्रिमसप्ताहे चिन्तयामि। नाम अस्माकं कार्यालयः भवति मीटिङ्ग् भवति तेषां तथापि अहं पूर्वमेव सूचयामि। अस्तु दिनमेकं पूर्वं सूचयामि। तथा स्वीकुर्मश्चेत् अस्माकं भवति। पुनः अपि दशकुमारचरितमस्ति खलु तदपि एका कार्यशाला अस्माभिः चिन्त्यते अस्मिन् मासान्ते। नाम इदानीं मया अन्विष्यमाणमस्ति पाठयितुम् अन्तर्जालमाध्यमेन एव भवति। जनवरी मासे न जून् मासे एका मासान्ते एका कार्यशाला निरन्तरं भवति प्रतिदिनं सायङ्काले। तत्र किम् इति सायन् महोदय उक्तवान् आसन्। पश्यामि किं तत्र कार्यशाला विषये भारती सम्पत् इति संस्थातः भवति कार्यशाला। तावत् वा महोदय? न तथा नास्ति तथा नास्ति। अत्र वयं चिन्तयामः तस्मिन् विषये अहं सूचयामि। कश्चित् पाठयति अन्तर्जालमाध्यमेनैव केवलं लिप्यभ्यासः पुनः प्राक्टिकल् तद् सम्पादनीयम् एतद्वयं कार्यम्। अस्तु महोदय धन्यवादः। पुनर्मिलामः। धन्यवादः। धन्यवादः।